यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि, जयं देहि, यशो देहि, विशो जयी। ॐ प्रचण्ड दत्त दर्पघ्ने चण्डिके प्रणताय मे रूपं देहि, जयं देहि, यशो देहि, विशो देहि। ॐ कृष्णेन संस्कृते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि, जयं देहि, यशो देहि, विशो जयी। ॐ हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि, जयं देहि, यशो देहि, विशो जयी। इन्द्राणि पति सद्भाव पूजिते परमेश्वरी रूपं देहि, जयं देहि, यशो देहि, विशो जयी। देवी भक्तजनदामदत्तानन्दोदय अम्बिके, देवी भक्तजनदामदत्तानन्दोदय अम्बिके रूपं देहि, जयं देहि, यशो देहि, विशो जयी। देवी प्रचंड दुर्दंड दत्त दर्प विनाशिनी रूपं देहि, जयं देहि, यशो देहि, विशो जयी। ॐ पत्नीं मनोरमां देहि, मनोत्तानुसारिणीं तारिणीं दुर्गसंसारस्य सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठे नरः स तु सप्तशती संख्या वर्माप्नोति सम्पदाम्। ॐ रूपं देहि, जयं देहि, यशो देहि, विशो जयी। ॐ अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषि, अनुष्टुप् छन्दः, चामुण्डा देवता, अङ्गन्यासुक्तमातृबीजं, दिगम्बदेवतास्तत्त्वं, दिगम्बदेवतास्तत्त्वं, श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठं गत्वेन जपे विनियोगः। ॐ नमः चण्डिकाय, ॐ नमः चण्डिकाय, ॐ नमः चण्डिकाय, नमः चण्डिकाय। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्य कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तिष्णुष् महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं, पंचमं स्कन्दमातेति, षष्ठं कात्यनायति च, सप्तमं कालरात्रीति महागौरीति चाष्टमं, नवमं सिद्धिदात्री च न दुर्गा प्रकीर्तिता। उक्तानि तानि नामानि ब्रह्मणेव महात्मनः। ॐ ब्रह्मणेव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे, अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे, विषमे दुर्गमे चैव भ्यार्ताः शरणं गता, न तेषां जायते किञ्चिद् शुभं रणसङ्कटे, नापदं तस्य पश्यामि शोक दुःख भयं नहि। यस्तु भक्त्या स्मृतानूनं तेषां बुद्धिः प्रजायते। ये त्वां। स्मरन्ति देवेशी रक्षसेतान संशय। प्रीति संस्था तु चामुंडा वाराही महिषासना ऐन्द्रीगत्समारूढ़ा वैष्णवी गरुड़ासना माहेश्वरी वृषारूढ़ा कौमारी शिखी वाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेत रूप धरा देवी ईश्वरी विश्ववाहना। ब्राह्मी हंस समारूढ़ा सर्वाभरण भूषिता इत्येता मातरः सर्वाः सर्वयोग समन्विताः नानाभरण सुभट्या नानारत्नोपशोभिताः। ॐ दृश्यन्ते रथमारुणा दिव्यः क्रोध समाकुलाः शंखं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमम्। ॐ दैत्यानां देहनाशाय भक्तानां भयाय च दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानित्यं देवानां च हिताय वै।